मारोम कर्मसु शत्रु नक्षत्र नक्षत्र वृक्षमिताम विलिखित साध्या विधान कर्मवताम सचतुस्तत्वारित तत्त्वैजाम होम कर्म मारणकारम तत्र मारणं भवति पुत्तलिका प्रयोगः अपि मारणे भवति यत्र मारणादिकं ब्रह्मणः परिमर इत्युपासीत अर्थात मारशत्रुनिग्रहादिषु अपि विद्यायाः एव विद्याम् एव आश्रयेत अस्य कृते शेनयागादिकम् अन्यत् शास्त्रान्तरेषु यत् लिखितं तत् न कुर्यात्। हाँ जी पठ्यतां मारहोम कर्मणि मारणे पुत्तलिका प्रयोगः अत्र संक्षेपेण नक्षत्रवृक्षकाष्ठेन शत्रोः प्रतिकृतिं निर्माय तस्मिन् प्राणप्रतिष्ठां विधाय मरीच मधु प्रत्यकुपुष्पी अस्य परागं सम्मिश्र्य तस्य साध्यस्य हृदयं मुखम् अविषिच्य तस्मिन् तां प्रतिकृतिं जले निमज्य तस्य पाचनेन शत्रुः एकसप्ताहाभ्यन्तरे म्रियते। सा एव तादृशी एव प्रतिकृतिः यदि असकृतप्रतिष्ठितसमीरणा च विशदधिया अर्थात नक्षत्रवृक्षेभ्यः निर्मितां प्रतिमायां प्राणप्रतिपुत्तलिकायां प्राणप्रतिष्ठां विधाय राजीतैलेन तं संलिप्य त्रिष्टुपमन्त्रस्य विलोमपाठं कुर्वाणः यदि अग्नौ तस्य प्रतापनेन शत्रुः ज्वरेण दाह तस्य ज्वरादिदाहः भवति और तस्य येन केनापि अंगेन छित्त्वा येन अंगेन होमः क्रियते तस्य तस्मिन् अंगे बाधा भवति और सर्वान्ते शत्रुः म्रियते। यावत् प्रोक्तान् भूतवर्णान् दश युगशो बिन्दुयुक्तान् नमोन्तान् योनेरमध्यास्त्रिमध्येषु पुनरत संस्थाप्य भूता भवार्णान् वर्णैस्तैः साकमगनैर्मनोऽपि कुलिशाद्यै स्वचिह्नैः समेतं कुर्यात् कर्माणि सम्यक् पटुविशदमतिः स्तम्भनात्यानि मंत्री अस्मिन् पटले मातृकावर्णेभ्यः तत्तत् पंचमहाभूतानां यथा पुरा भूतलिपि अक्षराणाम् अस्य सर्वादौ उल्लेखः आसीत् तद्वत् पृथिव्यादि पंचमहाभूतानां दश वर्गान् विभज्य प्रत्येकस्मिन् वर्गे एकैकस्मिन् वर्णे तस्य उपरि बिन्दु नमः इत्यादिकं दत्वा योनि त्रिकोण इत्यादिकं निर्माय तस्य प्रथमवर्णे योनि त्रिकोण द्वितीये तृतीये चतुर्थे दक्षिणावर्तक्रमेण पञ्चमवर्णपर्यन्तं तत् लिखित्वा तस्य अनन्तरं त्रिकोणे त्रिष्टुवाक्षरस्य अर्थात् अत्र निग्रहादौ विपरीतं प्रतिलोमेन इति लिखितम् अतएव तत्र इहापि प्रतिलोमेनैव लेखनीयम्। येषां वर्णानां त्रिकोणस्य मध्ये त्रिष्टुवाक्षरे देवतादीनां वज्रचिह्न इत्यादि वर्णानुकूलं वक्ष्यमाणं रक्षानिग्रहादि प्रयोगानि सन्तु तत्र रक्षा इति भवति विलोमम् और निग्रहः भवति प्रतिलोमम्। अग्रे 72तमः पठ्यते उदद गदादिललाः कौर्णकौ चतुर्थार्णकावसौ वारः दृष्टे द्वितीय रक्षावन्ने रद्मन्जवयो निकादीयकाः मरुतः कपोल बिन्दुक पंचम वर्णा सहु तथा व्योम्नः मनुकूपरेकविमन्त्री करोतु कर्माणि तस्य संसिद्धेय उन्मत्पक्ष्वेलनेत्र द्रुम भवसमिधां अस्य भूतलिपिः भूतानां पंचमहाभूतानां वर्णाः अत्र दीयन्ते तत्र ग ज ड द भ ल अड दशवर्णाः पार्थिवाः भवन्ति री री और ये चतुर्थवर्णः घ झ ढ ध भ औ व स दशवर्णाः जलवाचकाः और ई ए ऐ एतेषां द्वितीयवर्ण ख छ ठ थ फ र क्ष दशवर्णाः आग्नेया भवन्ति अद्वन्द्वः आ और योनिः ए ऐ और कादि का च ट त प य श दशवर्णाः वायवीयाः और कपोलवाचकाः अर्थात लिरि लिरि ये कपोलवाचका इति न्यासस्थाने कपोलयो रीरि लिरि लिरि इति अनयोः न्यासः क्रियते
लिरि अतैव कपोलवाचका वर्णाः बिन्दुवनस्वारवर्गाः पञ्चम पञ्चमा ङञण नम श ह दशवर्णाः आकाशतत्त्वात्मक एवं पृथिव्यादि आकाशेषु आकाशतत्त्वानां वाचकाः वर्णाः भवन्ति। तस्य एकवारं पूर्वम् अपि प्रसङ्गः आगतः, तत्र किञ्चित् भेदः वर्तते। मारणे उन्मत्तक्षेणनेत्रद्रुमप्रभवसमिधां सप्तसाहस्रकान्तं प्रत्येकं राजितैलालुलितमतहुनेर्माहिषाज्याप्लुतं वा कृष्णाष्टम्याद्यमेवं सुनियदचरितः सप्तरात्रं निशायां निस्सन्देहोऽस्य शस्त्रुच्च यदि किल निजं देहमाविष्टमोह। तो धत्तूर और विषतिन्दुक कुचिला इत्यस्य मूलेन और अस्य अंगेन मूलेन और किं मूलः मूलेन अस्य समिधां मूलेन मूलेन अस्य सप्तसहस्र समिधां निर्माय राजीतैलेन अभ्यक्त्य महिषी घृतेन संसिच्य अभिषिच्य कृष्णाष्टम्याम् आरंभं कृष्णाष्टमीम् आरभ्य चतुर्दशी पर्यन्तं रात्रौ सहस्र समितिभिः सप्तरात्र पर्यन्तं प्रतिलोमनुष्टुभमन्त्रस्य दुरितात्यविनिः विनीत्यारीतादु एवं विपरीतम् उच्चारयन् यदि होमः क्रियते तशत्रुः उन्मत्तः भूत्वा स्वात्मानं घातयति। द्वितीयं विपठ्यताम्। समुद्रे चामुद्रे कामुद्रे च सैङ्गुरीरपीठे पाब्दरक्तावृत्तकृतं कृत्वा अधोवदनां जले घटघटाः दिच्यते क्वाथयेत् कप्ताहं ज्वलनं जपन् विशतरयोर्यट्यास्त्रत्पालनं कुर्वन् सप्तदिनान्तरे यमपुरक्रीडापरात्यादरि अर्कत् हतं दीप्तं करैर्बाष्पदा वायुक्रैर्दवन् ज्वालाकुलस्यादिकं ध्यायन् वैरिणमुत्क्षिपेदजलमो मन्त्रं जपन् नृत्यते। शत्रोः मारणार्थम् एवं कुर्यात्। अर्थात् आर्द्रांशुकः अर्क मदारवृक्षस्य निर्मिते रथे उपविष्टां सर्पाणां मुखरूप रज्जुना ग्रस्तं तत्र साध्यम् एवं ध्यायेत् यत् मदारवृक्षनिर्मिते रथे स तु उपविष्टः सर्पेभ्यः तस्य करचरणादीनि बद्धानि सन्ति। अधोमुखः नग्नः तिलतैलेन विलिप्तः विषपीडादिभिः आहतः भयंकर सूर्य किरणेभ्यः संतप्तः वायुना अत्यधिकः उद्दीप्तः शत्रुः एवं शत्रुं विचिन्त्य त्रिष्टुपमन्त्रेण अभिमन्त्रितं जलं अभिमन्त्र्य दूरं विनिक्षिपेत तद्भवति मारणम्। और एवमेव आर्द्रवस्त्रं धृत्वा विष्टिकरणे त्रिष्टुपमन्त्रेण उक्तसंख्या जपम् आरभ्य सप्तदिनपर्यन्तं सर्षपतैललिप्तमरीचिभिः होमेन शत्रुः उन्मत्तवत् प्रलापं करोति और मूर्छितः भवति, असन्निपातज्वरेण पीड्यते। एवं ज्वरजनकस्तावश्यताधिकाय प्रयोगः कालस्य पत्रे भुजपत्रे शत्रोः अभिधानं लिखित्वा उभयतः विलोमः प्रतिलोमः जातवेदमन्त्रं विलिख्य भूमौ निखननेन तस्मिन् वेदीं निर्माय अग्निं संस्थाप्य अग्निं सम्पूज्य मरीचहोमेन शत्रुः तीव्रज्वरेण पीडितः सन् म्रियते। यद्वा तं यन्त्रं तथा निस्सार्य जले निक्षिप्य शत्रुः वशगः भवति। सिंहस्तां शरणिकरै पठ्यताम् उच्चाटनम्।
सिंहस्थां तरणिकरैः वृषावनुवक्त्रैः धावन्तीं रिपवनभावमानमेन सञ्चिन्त्य क्षिपतु गलन्तिने विद्ये जपत्वाम् अमुं मनुमपि तातनाय तीव्रं कृत्वा कुण्डलमङ्गट अस्य उत्पादनाय अग्नि प्रज्वलित बाणैः, यत् बाणः भवति, बाण ये शिलीमुखः, तस्य अग्रभागं प्रज्वलितं भावयन् और धनुषि सज्जीकृत्वा और सिंहारूढ़ भगवती भयग्रस्तः पलायमानान् शत्रून् पृष्ठतः तन्बाणेभ्यः प्रहरति। एवं चिन्तयन् एवं ध्यानं कुर्वन् त्रिष्टुपमन्त्रेण अभिमन्त्रितं जलं यदि सूर्यं प्रति निक्षिपेत चेत् तेन शत्रूणाम् उच्चाटनं भवति। भयं ददाना हृदयेषु शत्रवः, ये रुद्र्याम् अपि येषां प्रयोगाः सन्ति अप्रतिरथसूक्ते और मन्युसूक्ते अपि वर्तते। भयं ददाना हृदयेषु शत्रवः पराजितासो अपनिलयन्तां हुं फट्, रुद्र्यां तस्मिन् अपि वर्तते। मामीशां कञ्चनोच्छिषा, यद् वेदे वैदिकप्रयोगाणां तत्र प्रयोगविधि अस्मिन् युगे परमेश्वरेण तत्कीलिताः सन्ति। यथा रुद्र्यां मन्त्राः सन्ति मारणाय, मोहनाय, सवित्र्यानापो गदय सन्तु दुर्मित्र्याः, तस्मै सन्तु शरभ्ये ब्रह्म संशिते गच्छामि मित्रान् प्रवद्यस्व मामीशां कञ्चनोच्छिषः इत्यादि मंत्राणां विनियोगेन कलौ तत् न सिद्ध्यन्ति। अतएव भगवतः परमेश्वरेण आगमशास्त्रं निरमाय तेषां प्रयोगेण मारणादीनि उपदिष्टानि, किन्तु अत्रापि मारणादीनां गर्हितत्वं यावत्तु यथावत् वर्तते। विधिवत विज्वाल्या नलमन्वहमारभ्य गन्धपुष्पादि सन्ध्यासु जपा च मनुरयं वाकांक्षित सर्वसिद्धकल्पतरुः। तो एतावता यत्किमपि लिखितं पञ्चदुर्गादिभिः बलिदानं यदुक्तं तत्र मन्त्री निशायां स्थण्डिलं निर्माय न्यासक्रमाद् भगवतीम् अर्चयन् गन्धादिभिः अन्धसाः अन्नादिभिः अन्नेन अन्नस्य विगरेण अन्धसा च विगिरेत मन्त्री निशायां बलिं जप्त्वा मन्त्रं ममुञ्जरोगसहितं कृत्या निकृत्याग्रताः। अनेन कृत्यानां व्याकचैतावता यद्मीमांसितं तत् प्रतिपक्षैः येषाम् उपरि साधकस्य उपरि अपि कर्तुं शक्यते। तो तस्य कृते विपरीतकरणी तत्र विद्या भवति। तत्र प्राङ्गणे स्वप्राङ्गणे गृहे वेदीं निर्माय रात्रौ भगवत्याः षोडशोपचारेण पूजनं कृत्वा दुर्गाम्बिकायाः तदनन्तरं यथोक्तसंख्या जपं विधाय भक्तबलिं दत्त्वा तेन प्रसन्ना भगवती सिंहवाहिनी शत्रूणां कृत्यां नाशयति। कृत्याजन्य बाधां रोगादिबाधां नाशयन्ति। तत्र तमहं बलगमुत्किरामि इति यजुर्वेदे यत् कृत्या बलग रक्षोहणं बलगहनम् इत्यादि मंत्राणां प्रयोगाः सन्ति ते आगमशास्त्रे सरलीकृताः, किन्तु इहापि अधिकार दीक्षादि अपेक्षा सर्वथा वर्तते। विदितदधिज्वाला नलमन्वहामाराध्य गन्धपुष्पाद्यै सन्ध्यासु जपा च मनुरयम् आकाङ्क्षित सर्वसिद्धकल्पतरुः। द्रावणं कुसुमसरलुलितलवणैर्वारुणवदो जुहोतु सन्ध्यायां मन्त्रार्णसङ्ख्यमग्नैरैकेन द्रावयेदरीन् अचिरात्। द्रावणं भवति भिया भिया शत्रवः उच्चाट्यन्ते तेषां द्रावणं भवति। तत् कथं भवति? पश्चिमाभिमुखः पुष्परसादि मधुमिश्रितेन लवणेन त्रिष्टुपमन्त्रं जपन् च द्रावणं भवति। द्रावणम् अपि रक्षणम् एव भवति, निग्रह एव द्रावणं भवति। अतैव मन्त्रं जपन् इति विपरीतं विलोमेन जपन् शत्रूणां विद्रावणं भवति। साधकरक्षाप्रयोगः रक्षा सकृदेव रक्षायां जातिभेदसे सुनवाम इत्यादि क्रमः। शुद्धैश्च तण्डुलैरथ हविभिरपि निष्पाद्य पञ्चगव्यमपि पुनः पठ्यत।
घृतेन तेन जुह्यादक्षसहस्रं सनेदसम्पातम् निधने द्वारे अवसम्पाकं कृत्नक्षत्रवीक्षितेन ग्रहादयो वीत्या कर्तारमेदकृता कृत्या सर्वात्मनान्तनास्तरि ब्रह्मद्रुमफलकान्ते मन्त्रिक्रमाकोटियुते कोणोदराणि हित्वा मायाबीजं सकामं मध्यगते विलिखेत्क्रमेण मन्त्राक्षराक्षशिष्टेषु तेषु पोष्ठेषु तत्र मरुतः प्रतिष्ठां विराय निधाय वह्निमभिजूयात् श्रवणम् ये साधकस्य रक्षार्थं पञ्चगव्यं निर्माय हविः घृत इत्यादीनां सह षष्टिसहस्र होमे कृते सति अत्र होमः नाम यतो हि अत्र रक्षा भवति अतएव अत्र जातवेदसे सुनुमाम इत्येव क्रमः विप्रतिलोमेन अत्र न क्रियते षष्टिसहस्र होमेन तस्य यज्ञशिष्टासनः यदि वा सम्पाताहुतिः तत्र प्राङ्गणे गृहे द्वारे तत् निखन्य शत्रूणां या प्रेष्ट कृत्या भवति यां कल्पयन्ति नोरयः कृत्यां क्रूरां वधूमिव तां ब्रह्मणापनिर्नुक्षमा प्रत्यक्करतारमृच्छतु अनेन ये वैदिकाः अनेन मन्त्रेण कृत्यादिदोषान् प्रतिकुर्वन्ति परावर्तयन्ति हिन्दू आगमशास्त्रे ये अत्र अनधिकृताः तेषाम् उपकाराय केवलं जातवेदसमन्त्रः अपि वैदिक एव किन्तु अत्रस्य आगमिकत्वात् अस्य पृथगेव विनियोगः वर्तते अच्छा भूविवादशमनयन्त्रनिर्माणविधि कस्य भूमिः केनचित् क्वचित् एकेन किं कृतम् अन्यस्य भूमिः अन्यस्मै विक्रीकृतम् यस्य भूमिः आसीत् स क्रेतारं बाधते तत् कथयति मम पार्श्वे पत्राणि सन्ति यस्य भूमिः आसीत् स तु कश्चित् अतीव पीवरः बलिष्ठः तेन स भीषयित्वा ततः उत्सादितः येन विक्रीतं तस्मै तेन वराकेन धनमपि दत्तं तस्य धनमपि वीतं भूमिश्च अपगता एवं यदि कश्चित् प्रसङ्गः स्यात् चेत् तर्हि साधकः किं कुर्यात् पलाशवृक्षफलके पूर्वपश्चिमादिमुखे अष्टौ रेखाः पलाशवृक्षे अष्टौ तिर्यग् अष्टौ ऋजुः अष्टौ रेखाः अष्टाष्टरेखां निर्माय तत्र सप्तक ऊनपञ्चाशत् कोष्टकानि विलिख्य तेषु मध्ये एकैकस्मिन् क्लीं ह्रीं इति बीजं विलिख्य तस्य कर्माङ्कितं तत्र विवादशमनं कुरु इत्यादि कामनां तत्र अंकितं कृत्वा यन्त्राणां कोष्ठेषु चतुष्षु कोशेषु परित्यज्य चतुश्चत्वारिंशत् कोष्ठेषु जातवेदसमन्त्रस्य 44 वर्णान् विलिखेत तदनन्तरं यन्त्रस्य प्राणप्रतिष्ठां कृत्वा अग्निस्थापनं कृत्वा पूजनादिकं सम्पाद्य 1,000 आहुतिः दत्त्वा घृतसम्पादादिकं यन्त्रे तत्र निर्णयजनं भवति जातवेदसे सुनुवांसो रात्रितो निदहातिवेदसनपरे दुर्गांशानावेशन दुर्गाग्निः दुर्गाम्बिकायै स्वाहा दुर्गाम्बिकायै इदं नमः तत् संस्रवः वर्तते तेन तत्तेन यन्त्रम् अविषिच्य यन्त्रे तत् विनिक्षिप्य तं यन्त्रं यस्मिन् भूमौ विवादः स्यात् तत्र निखनेत तत्र भूमिसम्बन्धी सर्वे विवादाः और सर्वविधाः उपद्रवाः नश्यन्ते गृहपुरादिरक्षायै प्रयोगः पठ्यताम् घटमान गृहपुराष्ट्राभिगुप्ते तिक्तः मध्येष्टाशान्तासूर्चकुण्डानामारच्य नवकमपि विधिना निवपेरक्रमथा सिंहधनुक्तागयायिनी दिनेशे तिथिषु कालाग्न्यां वेषु विशाखाग्निमूलभाज्येषु वारेषु मन्दवार्पतिवर्जा सर्वे प्रशस्यन्ति तथा तत्त्वनमगासु प्राजापत्ये च कर्म पूर्वीता द्वादशसहस्रसङ्ख्यम् प्रजपेत गायत्रमपि दिशा प्रोक्तं मध्ये च मूलमनुना तदा युधे अष्टदिक्सु चक्राब्दे सकपालान्ते पृथगपि संस्थापन कर्म निगदितं विधिवत् साक्षात् देवता अपयोरिपूज्य यथः क्रमेण मन्त्रितमः
कुर्यात् बलिं दिनग्रहकरणेभ्यो लोकपालराशिभ्यः। लोकपाल राशिभ्यः। अनेन मन्त्रेण किं भवति, गृहपुरादि रक्षा भवति। तत्र विधिः बालुका पञ्चगव्य मृद उपल इत्यादिभ्यः यदि होमः क्रियते अनेन, तो तत्र यावत् तस्य नगरस्य परिमाणं भवति तावत् आहुतीनां संख्या भवति। यदि गृहस्य रक्षा स्यात् तर्हि एकप्रस्थपरिमिता आहुतिः भवति। यदि नगरस्य रक्षा स्यात् तर्हि एक आढक चतुः प्रस्थपरिमितं, प्रस्थ इति ये पर्वतेषु पाथा इति कथ्यते। हिमाचलेपि कश्चित् मानकं भवति एक प्रस्थ। तथा राष्ट्ररक्षार्थं घटपरिमितम् अर्थात् षोडशप्रस्थ परिमितं सिकताम् आदाय तेन होमः क्रियते। मध्येष्टाशान्तासु च कुण्डकानाम् आरचय्य नवकमपि तदन नवकुण्डानां सूर्यादि यदानीं यस्य नगरस्य ग्रामस्य राष्ट्रस्य वा रक्षा करणीयं तदानीं मेषे सूर्यः मेषसिंहधनुः इत्येतेषु कस्मिंश्चित् विराशौ राश्यां यदानीं सिंहः यदानीं सूर्यः प्रविशति तदानीम् अष्टदिक्षु और मध्ये च नवकुण्डान् निर्माय तेषु होमं कुर्यात्। तिथिषु च कालाष्टम्यां भेहु नक्षत्रेषु कालाष्टम्यां और नक्षत्रे विशाखा अग्नि मूल हस्त ये अग्नि नक्षत्रं किं भवति? कृत्तिका अनुराधा वा? लम्यन्ते स्वामीचरण अग्निः कृतिका वर्तते। कृत्तिका नक्षत्रेषु विशाखा अग्नि मूल हस्त श्रवण मघा भग येषां वारेषु शनि बृहस्पतिं विहाय अन्यासु तिथिषु नक्षत्रवार रक्षा विधानं क्रियते। होम विधानं तु यथा बालुकया यावत् होमः क्रियते तत्र बालुकायाः परिमाणं यावत् ग्राम नगर इत्यादि भेदेन भिन्नं भवति। हस्तश्रवणमघासु प्राजापत्ये च कर्म कुर्वीत। रोहिणी नक्षत्रेषु एतान् नक्षत्रान् आरभ्य अपि तत्र आरब्धुं शक्यते। तो तत्र आग्नेयगायत्र्याः 12 सहस्रं जपं कुर्यात्। मध्ये च मूलमनुना तदायुधैरष्टदिक्षु चक्राद्यै सकपालान्ते पृथग्भिः संस्थापनकर्म निगदितं विधिवत्। तत्र भगवत्याः रक्षाविधाने यत् एक विलक्षणं विधानम् अपि यत्र वर्तते शास्त्रान्तरेषु तस्मिन् घटे दिक्षु विदिक्षु वा घटस्थापनं विधाय मध्यमे घटे मूल मंत्रेण जातवेदसे सुमामिति मंत्रेण दृष्टुभशक्तिम् आवाह्य प्राणप्रतिष्ठादिकं संपाद्य अष्टदिक्षु और घटेषु शंख चक्र कृपाण खेट बाण धनुष त्रिशूल कपाल इत्यादि आयुधानां चक्राय नमः इत्यादि आयुधानां मंत्रेभ्यः पूजनं कुर्यात्। ताश्च देवताः परिपूज्य यथाक्रमेण मंत्रितमः कुर्याद् बलिं दिनग्रहकरणेभ्यो लोकपाल राशि दिनग्रहकरण लोकपाल राशीनां कृते बलिदानं कुर्यात्। यथाक्रमेण मंत्रितमः चक्रादिमन्त्रैः पूजनं सूचितं गृहादि बलिमन्त्राश्च सूचिताः। तो एतावता स्वनगरस्य रक्षा स्वग्रामस्य रक्षा स्वभवनस्य रक्षा इत्यस्य कृते मन्त्राणाम् उल्लेखः आसीत्। इदानीं परनगराणां विध्वंसाय कथावत् ये प्रयोगः वर्तते पठ्यताम्। सिकता षोडश कुडवम् लोक संख्या क्या और तो स्वामी? षण्णव सिक्का षोडशकुडवं ब्रह्मद्रव्यभाजने अन्नगव्याक्तं
निर्वपति यदि विधिना तम देशं ग्रामं करोति चतुरब्दात् अर्घे जत्ते अब्दिगायाम् अपरिमित जलायां समादाय शुद्ध सम्यक् संशोधयित्वा तपमनुसिक्का शूर्पकोणैर्विशोध्य संस्तुद्धे पंचगव्ये सुमतिरथ विनिक्षिप्यता कुंभसंस्था मंत्राग्नौ मंत्रजापि द्विजतरुसमिदा भर्जयेत् कार्यहेतो एवं मृदुपलयो रदा संस्थाप्यन्ते स पंचगव्यास्ता वसुधा विप्रतिप्रतिक्षेञ्च पुष्टि च कुर्वते क्रमशः रथचरणदर गदाम्बुजहस्ता निष्टप्ततात कुम्भनिभा सकृतपयोन्भो होमान् महतीं लक्ष्मीं समावहे दुर्गा व्रीहिभिरन्नैः क्षीरैः सुमद्भिरपि दुग्धविरुद्धमाज्यैः मधुरत्रय मधुरैर्महती मर्धिं करोति हुतविधिना यद्यवाञ्छति पुरुषस्तत्तमुच्य प्रभावतः साध्यं सग्रह नक्षत्राद्यं सगरि सगिरिपुराग्रमातानां काननां वसुदां साहिकभक्तभषोपलमुदिग्धं दहति हिमतिमान् नयन्नमेतेन। पूर्ण संपूर्णं जातम्। ये श्रीस्तोत्रैः पेशम्बर् एवं प्रोत्थापयति च मन्त्रेया अनेन निशितधीरमन्त्री पुंसां केन कियद्वा मन्त्रस्याख्यायते अस्य सामर्थ्यं तस्मात् एनं मनुवरमविष्टाप्तये संयतात्मा जप्त्या नित्यं सौतयुधिमुक्त्वा दर्शयिता भक्त्या सुमतिरविशेषाधिकं कर्म जातं कर्तुं भक्ता सदाख्या। अच्छा, अत्र अग्रे अग्रे लवणचाण्डाली इत्यस्य प्रयोगः वर्तते। अस्मिन् जातवेदस्य मन्त्रस्य और त्र्यम्बक इत्यस्य अग्रे भविष्यति, किन्तु अत्र त्र्यम्बक जातवेदस्य तदनन्तरं संवित् संज्ञानसूक्तम् इत्यस्य प्रयोगविधिः। एवम् अस्मिन् बहु अकामः सर्वकामो वा मोक्षकामो उदारधि तीव्रेण भक्ति योगेन यजेत पुरुषोत्तमम् इति अधिकृत्य अत्र काम्याः कामना सकामाः अपि सन्ति, निष्कामाः क्रियेत चेत् तर्ह्यतीव शोभनम्। बिन्दोर दक्षिणभागे प्रसृतायाः तस्याः वामायाः शिखरमूले वक्रीभूता दीर्घभूता तत्र बिन्दोर दक्षिणभागे इति त्रिकोण मूलत्रिकोणनिर्माणे वामा ज्येष्ठा रौद्री इति कलानाम् इति देवीनाम् एकादशाधारबीजम् अर्थात् ऐं बीजम् अस्य पर्यायः वाग्भवबीजस्य पर्यायः अपि त्रिकोण इति मन्यते। यदेकादशमाधारं बीजं कोणत्रयोद्भवम्। ये संपूर्णं किं वर्तते द्विवेदी बीजं कोणत्रयोद्भवम्। जी संपदा यदेकादशमाधारं बीजं कोणत्रयोद्भवम् ब्रह्माण्डादिकटाहन्तम् जगदद्यापि दृश्यते जगदद्यापि दृश्यते। तो त्रिकोणे आदौ तस्य अग्रिमं कोणम् आरभ्य अग्रकोणम् आरभ्य ईशान आग्नेयान्तं प्रसृते रेखे वामा ज्येष्ठे और तदनन्तरं तिर्यगाग्र रेखे रौद्री वामा ज्येष्ठा रौद्री इति दीपकाचार्य मते एवं भवति शृङ्गाटकात् कारतां गतः। तो शृङ्गाटकं त्रिकोण एव। शृङ्गाटकं त्रिकोण एव। रौद्री तु वामा शिखा ततो ज्येष्ठा। अत्र शिवा इति पाठः श्रेष्ठतरः प्रतीयते। शिखा इत्यस्य संगतिः सम्यक् न भवति, तथापि ऋजुविमर्शनीकारेण शिखा एव पदं स्वीकृतम्। अत्र वामा शिवा ततो ज्येष्ठा शृङ्गाटकाकारताङ्गता रौद्री तु परमेशानी जगदग्रसनरूपिणी। तत्र शिवा इति शिव एव शिवा विना भाव विवेक्षया वामा शिवा इति पाठः अर्धरत्नावलीकारस्य पाठः शिष्टतरः समीचीनं प्रतीति। वामा शिवा तथा ज्येष्ठा वामा शिवा बीजस्य प्रथमाङ्कुररूपेण स्थिताया शक्तिर्विमर्शशक्तिः शक्तितापन्न आत्मनः संकोच भावेन अधोमुख आगमहस्त हस्तत्ववर्णादि षडद्ध सृष्टिमार्गः ताः समस्ता यो उपसंहारेण स्वस्वरूप परमविकासं मात्य विकासम् आत्मसात् कुर्वति। तत्र एभ्यः शृङ्गाटकाकारतां कथं प्राप्ता इत्यस्य निरूपणम् एवं कृतम्।
वामा इति पाठः जातः। इदानीं दशमश्लोकः अद्य विचार्यते। एषा सा परमा शक्तिः एकैव परमेश्वरी त्रिपुरा त्रिविधा देवी ब्रह्मविष्णुईशरूपिणी। अत्र रुद्रचण्ड्यां वर्तते। एकैवाहं जगत्यत्र द्वितीया काममा परा पश्येता दुष्टं मय्येव विशन्त्यो मद्विभूतयः। तो एषा सा परमा शक्ति एकैव परमेश्वरी। ज्ञानेच्छा क्रिया वामाज्येष्ठा रौद्री अंबिका इत्यादि रूपेण भगवती एका एव भगवती तान् रूपान् विभरति। आगमिक पक्षे शैवागमेषु तो परमेश्वरस्य स्वातन्त्र्याख्या शक्तिरेव ज्ञानेच्छा क्रिया इत्यादि रूपेण जगज्जन्मादि हेतुः भवति। तो सा वस्तुतः एका एव परमेश्वरी। सा एका परमेश्वरी त्रिपुरा और त्रिविधा त्रिप्रकारतांगता सा देवी त्रिप्रकारतांगता ब्रह्म विष्णु ईश रूपिणी भवति। वत्र ब्रह्मणः क्रियाशक्तिः, विष्णोः इच्छाशक्तिः, ईशस्य ज्ञानशक्तिः एवं ज्ञानेच्छा क्रिया इति भिदा सा एका एव परमेश्वरी त्रिप्रकारमापन्ना त्रिप्रकारतामापन्ना। विमर्श रूपा आत्मवद त्रिपुरात्वम् अत्र त्रिपुरेति ते तत्त्वतः एषा सा परमाशक्ति एकैव परमेश्वरी इत्यनेन एवं विशिष्टायाम् असामान्यवैभवां संविदं स्वात्मतया प्रत्यभिज्ञापयति। असामान्यवैभवां विशिष्टवैभवां विशेष वैभव युतां संवित शक्तिं स्वात्मतया स्वात्मा भेदेन प्रत्यभिज्ञापयति महादेशिकः शिवः। परमाशक्तिरिति रेखा इति तदनुभूयोऽपि एका सा परमाशक्तिः तदनुभूयोऽपि कुटिलीभूय बिन्दुपश्चिमाग्नेय दिशां सृजयति। अस्य पूर्वमपि अस्य जातः और सिद्धनाथानां मतमपि यः अस्माभिः अधीतम्। अनजकं यत् परं ज्योति सर्वप्राणि हृदि स्थितम् अस्यापि विवरणं यः जातं। विमर्शरूपा आत्मवद एव अहमित्यव अवच्छिन्नत्वेन भासमाना। विमर्शरूपा आत्मवद एव अहमित्यव अवच्छिन्नत्वेन भासमाना न तु इदन्तया इत्यर्थः। यथा सर्वो जनाः अहमस्मि इत्यत्र न कस्यापि कोऽपि कस्यापि विप्रति अपि मूर्खस्य विप्रतिपत्तिः न भवति। नाहम् इति न कस्यापि विप्रतिपत्तिः, किन्तु अहम् अस्मि इत्येव सर्वो जनाः प्रत्येति। तो आत्मवेद अहमिति अवच्छिन्नत्वेन भासमाना भवति संविद शक्तिः विमर्शरूपा। तस्य इदन्तया तस्याः बोधः न भवति। तत्र मन्दमध्यानां बुद्ध्यादौ अवताराय इदन्ता इति ध्यानश्लोकादौ यत् पठ्यते तत्र प्रमाणं न भवति। त्रिपुरा प्राग्व्याख्याता त्रिविधा त्रिप्रकारा त्रिपुरात्वं कथं ब्रह्म विष्णु ईशरूपिणी शक्तित्रय अवष्टम्भेन ब्रह्म्याद्या मातरः। अत्र ब्रह्म्याद्या मातरः शक्तित्रयावष्टम्भेन तत्र ब्रह्म इति ब्रह्म अष्टौ मातृका। अत्र ब्रह्मा विष्णुः और ईशः रौद्री। यदा शुक्लयजुर्वेदीयानां संध्यायां भवति आदौ ब्रह्मा तदनन्तरं विष्णुः ईशः तदनन्तरं विष्णुः वैष्णवी। तो एवं शक्तित्रयावष्टम्भेन ज्ञानेच्छा क्रिया शक्ति अवष्टम्भेन ब्रह्माद्या मातरः इति अस्य वैकल्पिको अर्थः। ज्ञानशक्ति क्रियाशक्ति इच्छाशक्त्यात्मिका प्रिये त्रैलोक्यं संसृजत्येषा त्रिपुरा परिकीर्त्यते। ज्ञानशक्ति अवभासनात्मिका शक्ति, क्रियाशक्ति उल्लेखन रूपा शक्ति और इच्छा शक्ति विच्छेदनावभासन स्वातंत्र्यात्मा। विच्छेदन अवभासन स्वातंत्र्यात्मा। विच्छेदन अर्थात अत्र इदन्ताया विच्छेदः, विच्छेदन अवभासन विच्छेदनस्य अवभासन स्वातंत्र्यात्मा माया लक्षणा भवति इच्छाशक्ति। इहापि प्राधान्यम् इच्छाशक्तिरेव तावत् स्वीक्रियते। समवायिनी शक्तिः शक्तित्रयं मालिनी विजये व्याख्यातम्।
तदुत्तरत्र वक्ष्यामः। त्रैलोक्यं संसृजत्येषा त्रिपुरा परिकीर्त्यत इत्यस्य अयम् अर्थः। इत्थं तत्तत् क्रियावैचित्र्यविशेषेण अहन्ताभिधाना चेत् चैषा विमर्शाख्या शक्तिः ग्राहक ग्रहण ग्राह्यात्मत्रैलोक्यं संसृजति इति यस्मात् तस्मात् त्रिपुरा इति कीर्त्यते। तत्र ग्रहण ग्राह्य ग्राहकात्मक त्रिकं संसृजति, अत एव अस्याः नाम त्रिपुरा। तो एतावता ऋजुविमर्शिनी आसीत्। इदानीम् अर्थरत्नावल्यां किं वर्तते? परमाशक्तिः सा विमर्शशक्ति एकैव व्यष्टिसमष्ट्यात्मना पंच सूक्ष्मभेदभिन्नवर्णक्रमादिभूतं प्रकाशस्वभावं परमशिवरूपम् अकाराख्यबिन्दुम् आविश्य तत्र अकारबिन्दु आवेशः पंच तत्र पंचवयवाः यद् पंच सूक्ष्मभेदभिन्नवर्णाः यत् अकारः भवति यः अस्माभिः मीमांसितम् अकारः भवति परशिवरूपम् अकाराख्यबिन्दुम् आविश्य। अकारः पंचकोणात्मकः भवति, यथा त्रिकोणः ऐकारः त्रिकोणात्मकः भवति, एवं ओंकारः भवति पंचकोणात्मकः। पंचकोणात्मके प्रपंचे पंचभूत पंच तत्र अवयवात्मकत्वेन प्रविष्टा। सा एव कूर्मवद् आत्मनि संकोच्य पंचधा भेदमापन्ना पंचान् अवयवान् संकोच्य अवयवान् संहृत्य कामकलायाम् अंतर्भावयति, कामकला रूपतां प्राप्नोति। तत्र ईकाराक्षरम् आत्मसात्कृत्य निजेच्छया ज्ञानक्रियेच्छारूप बिन्दुत्रयात्मा आत्मनापि त्रेधा विभज्य मायाबीजस्य अंकुरायमाणाः सबरार्धरूपिणी पुनर अधोमुखी स्पंदति निजेच्छया च सृष्टिचक्रमूर्तिना भ्रूबिंदु भ्रूविल बिंदु मध्य बिंदुमंडलम मंडलाभिमानिनी इच्छाशक्ति बीज शिवतत्व राज सब्रह्म कारण सृष्टि रूपिणी पुनः तदर्हतात् हृद सूर्यमंडल व्यापिनी स्थिति चक्रेण इति प्रक्रिया शक्ति कामराज बीज विद्या तत्व सात्विक विष्णु कारण पालयित्री सा एव पुनः आमूलम अत्र एकैकायाः त्रिधा भेदमापन्नायाः शक्तेः विस्तरः अत्र वर्तते। सा कामकला ईकाराक्षरम् आत्मसात्कृत्य निजेच्छया ज्ञानक्रियेच्छारूप बिन्दुत्रयात्मना स्वात्मानं त्रिधा विभजति। आदौ पंचधा पंचावयवतां गताः अकारात्मना संपूर्णं सृष्टिजातं व्याप्नोति। अनुत्तर इति अकारः अकारस्य पर्यायः अनुत्तरम् इति भवति। पुनः कूर्मवद् पंचावयवान् उपसंहृत्य कामकलात्मना स्वात्मानं परिणमति। सा एव कामकला पुनः त्रिधा भेदमापन्ना ज्ञानेच्छा क्रियारूपिणी भवति। तोत्र ज्ञानेच्छा क्रिया नाम सृष्टिचक्रमूर्तिः। सृष्टिचक्रमूर्तिः आसां सृष्टिस्थिति विभज्य मायाबीजस्य द्वितीय अंकुरायमाना सपरार्थरूपिणी। एकस्तु माया अत्र द्विप्रकारा कामकला स्वीक्रियते। एकः कामकला भवति ककारस्य क्लीम् इति मादनबीजस्य ककार लकार वर्या कामकला भवति। यन्नित्ये तव कामराजमपरं मंत्राक्षरं निष्कलं ककार लकार वर्यं तत्सारस्वतमित्यवैति विरलः कश्चित् बुधश्चैद्भु। यस्य सारस्वत रूपेण उपासकाः कश्चिदेव विरलः विद्वान् भवति। द्वितीयः भवति मायाबीजस्य द्वितीय अंकुरायमाणा। तत्र हकार रकार वर्ज्य मायाबीजस्य अग्रे ईंकारः भवति सपरार्धरूपिणी पुनरधोमुखी स्पंदति निजेच्छया च सृष्टिचक्रमूर्तिना भ्रूविलं भ्रूमध्यम बिंदुः मंडलाभिमानिनी इच्छाशक्ति बीज शिवतत्वराज
ब्रह्म कारण सृष्टि रूपिणी ब्रह्मात्मिका पुनः अधस्तात् तस्य अधस्तात् भवति यतो हि अत्र प्रयोगक्रमेण उपरिष्टात् अधोधः गतिर्भवति इति अनेन लक्ष्मीधराचार्येण प्रोक्तं सौन्दर्यलहरी भाष्ये पुनस्तद अधस्ताद आहत सूर्यमंडली आहत आहिरित सूर्यमंडल व्यापिनी स्थितिचक्रेण प्रक्रिया आदौ भ्रूमध्ये भवति सृष्टिचक्रम हृदये भवति स्थितिचक्रम प्रक्रिया शक्ति कामराज बीज विद्या तत्व सात्विक विष्णु कारण पालयित्री सा एव पुनः आमूलम आमूलम मूलाधार पर्यंतम तत्वव्यापिका रुद्र कारण संहारयित्री स्थिता एवं शक्तित्रय बीजत्रय गुणत्रयादिभिः त्रिवृतकरण चकरा चरचना चतुरा अत्र त्रिवृतकरणं ये तत्र बृहदारण्यके पठित त्रिवृतकरणात् भिन्नं वर्तते त्रिवृतकरणं नाम एकायाः एव कामकलाया ज्ञानेच्छा क्रिया इत्यादि रूपेण त्रेधा भावापत्तिः एव भवति अत्र त्रिवृतकरणं त्रिविधा त्रिप्रकारा समस्त अर्थव्यापिनी त्रिपुरा इत्युच्यते ज्ञान शक्ति क्रिया शक्ति इच्छा शक्त्यात्मिका प्रिये त्रैलोक्यं संसृजत्येषा त्रिपुरा परिकीर्त्यते तो त्रिश्रीणां त्रैलोक्यम अत्र त्रैलोक्यम प्रमात्र प्रमाण प्रमेय इति भेद ग्राह्य ग्राहक ग्रहण भेदात्मकं त्रैलोक्यम तत्र लोक इत्यनेन भूरादिलोकानाम् अत्र उल्लेखः न भवति अतएव त्रिलोकानाम् अपि सृष्टित्वं भवति त्रिपुरा शक्तेः इच्छा शक्तिर्विच्छेदनावभास स्वातंत्र्यात्मा माया लक्षण समवायिनी शक्ति शक्तित्रयं मालिनी विजयतंत्रे व्याख्यातम् इति पठितं ब्रह्ममूर्तिम् आस्थाय अद्वभेदं सृजति सा विमर्श रूपिणी शक्तिः यदा तु क्रियाशक्तिराधिक्यं ज्ञानेच्छा शक्तियोर गुणभूतत्वं तदा विष्णुमूर्तिम् आस्थाय अद्वभेदं पालयति क्रियाशक्तेः अतिरिक्त क्रियाशक्त्याः शक्तिवती ज्ञानेच्छा शक्तयोः यदानीं क्रियाशक्तिः अतिरिच्यते तदानीं ज्ञान इच्छा शक्ति ज्ञानेच्छा इति द्वयोः अवरत्वं भवति गुणभूतत्वं तदा विष्णुमूर्तिः मूर्तिम् आसाद्य सा भगवती विमर्शशक्तिः अध्वभेदं पालयति यदा पुनः ज्ञानशक्तिराधिक्यं क्रियेच्छा शक्तियोर गुणभूतत्वं तदा रुद्रमूर्तिम् आरभ्य अत्र रुद्रः ये ज्ञानशक्ति केषाञ्चि कैश्चित् अत्र श्रीविद्योपासकः रामसलाईजी गता सन्ति वा रुद्रस्य क्रियाशक्तिपरत्वं यत् तत्र लिखितं तत् केवलं व्यामोहकत्वं यद् जनाः पुस्तकेभ्यः अधीत्य एव अनुष्ठानादिषु प्रवृत्ता न भवेयुः इति कृत्वा तत्र गोपायितम् वस्तुतस्तु रुद्रे क्रियाशक्तेः ज्ञानशक्तेराधिक्यं क्रियाशक्ति इच्छाशक्तयोः गुणभूतत्वं गौणभूतत्वम् इति पाठः श्रेष्ठतरः प्रतीयते गौणभूतत्वं तदा रुद्रशक्तिः प्रविलापयति अध्वरूपाणि षट्प्रकाराणि वर्णपद मंत्रकला तत्त्वभुवनाख्यानि तानि च शब्दार्थकानि वर्णपदमन्त्राणि शब्दात्मकानि कलातत्त्वभुवनानि अर्थात्मकानि तानि च कार्यकारणभावेन स्थितानि अन्योन्यकार्यकारणभावः भवति तत्र स्थूलं कार्यं सूक्ष्मं कारणम् उपरि स्थूलं सूक्ष्मम् इति द्विप्रकारेण व्याख्यातम् अत्र प्रथम एव प्रकारः अर्थात् वर्णाध्वः प्रकाशाध्वः भवति स्थूलः और वर्णाध्वः भवति सूक्ष्मः वर्णानि युक्तानि एव सप्तषष्टि प्रकाराणि वर्णानि सप्तषष्टि प्रकाराणि तत्र द्विषष्टिः त्रिषष्टिः सप्तषष्टिः संयुक्ताक्षराण्यादाय सप्तषष्टि प्रकाराणि वर्णानि सन्ति पदानि च वर्णसंयोगजानि एकाशीति पदानि मंत्राणि च पदजानि द्वादश श्लोक्यादि शुद्धपञ्चकं मायाकलानियति विद्या रागपुरुषाख्यानि शुद्धसप्तकम् प्रकृति गर्व अहंकार बुद्धिमन श्रुत तक्षु चक्षु घ्राण वाक् पाणिपाद पायोपस्थ
शब्दस्पर्शरूपरसगन्धौ वायुज्वलनसलिलधराख्यानि अशुद्धरूपाणि चतुर्विंशतितत्त्वानि। अशुद्ध भुवनानि चतुर्दशादिशतान्तानि चतुर्विंशतिः। तत्र कार्यरूपं मन्त्रभुवनद्वयं तत्कारणभूतपदेन पदतत्त्वद्वयेन प्रविलापयेत्। पदतत्त्वद्वयमपि स्वकारवर्णतत्त्वा कलात्मनि तौ च कलावर्णात्मानौ वाच्यवाचकभावेन स्थितौ इति कृत्वा वाच्यं कलाध्वानं वाचके वर्णात्मनि कारणे संहरेत्। तत्र क्षादिटान्तात्मनि चतुर्विंशति निवृत्तिकलामन्तर्भावयेत्। प्रादियादिघान्तसप्तकेषु प्रतिष्ठां कलानां वर्णानां समन्वयः कथं भवति? षकारम् आरभ्य टकारपर्यन्तं तत्र विलोमेन भविष्यति। क्षादिटान्तं किं भवति? उपवियोटि क्षं लं बं रं यं हं मं बं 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 नं डं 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 णं टं। क्षादिटान्त चतुर्विंशति तत्त्वेषु निवृत्तिकलायाम् अन्तर्भूता। निवृत्ति भवति पृथ्वी। यादिघान्त सप्तकेषु य झ झ झ झ झ छ च ङ घ घ घ घ ये अत्र भवति प्रतिष्ठाकला। जले गादिकान्त ग ख क ख ग घ ग घ ख क अत्र भवति विद्या। दीर्घस्वराष्टकेषु शान्तिः। आ ई उ लि रि ऐ औ अत्र भवति शान्तिकला। ह्रस्वाष्टके अ इ उ रि रि ए ओ अत्र भवति शान्त्यातीतकला। एवं वर्णान्तमध्वनि पञ्चकला अध्वसंहारप्रकारः। एवं पञ्चाध्वानामपि व्याप्यव्यापकभावेन स्थितानां वर्णक्रमान्तर्गतत्वमस्तीति वर्णक्रमः। वर्णक्रमरूपिणी चित्शक्तिरपि वैखर्यादित्रिभेदेन त्रितत्वगामिनी सा एव धामसंवितस्वरूपेणैव परस्वरूपिणी स्थिता सर्वतत्वरूपिणी त्रिवृतकरणात् पूर्वम् एकविधा एव चानुसन्धेया। तत्र वैखर्यादि त्रिप्रकारतां गता त्रितत्वगामिनी धामसंवितरूपिणी या चित्शक्तिः सा पूर्वम् एकविधा एव भवति इति अनुसन्धेया। ये त्रेधा किं भवति? अस्य त्रेधा भागमापन्नायाः अपि नानात्वं न भवति। सा च विमर्शशक्तिच्छात्मना कला चतुष्टयं कूर्मवत् संकोचयित्वा पञ्चकारणरूपेण अकुलबिन्दौ शृङ्गाटकात्मनि वर्तमाना शृङ्गाटके तत्कन्दाभिमाना अभिमानी कला चतुष्टयं ग्रसित्वा केवले बिन्दौ विशेष बीजात्मना अंतःसार विमर्श रूपेण स्थिता त्रिपुरा परिकीर्त्यत इत्यभिप्रायः। जी स्पष्टं भवति? भट्टजी न भवति? जी सम्यक् किञ्चित् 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 स्पष्टं भवति। अस्पष्टघटावभासः। स्पष्टघटावभासः अस्पष्टघटावभासः। अस्य कृते षडध्वनां वृत्तान्तं ये षडध्वा किं भवति, अध्वा षटकं किं भवति, विमर्शाध्वा प्रकाशाध्वा पद मन्त्राः तत्र भवन्ति। तत्त्वभुवन और तत्त्वकलाभुवन एतेषाम् एव प्रसङ्गः चलति। सूक्ष्मध्वः किं सूक्ष्मरूपिणी भवति, स्थूलरूपिणी भवति प्रकाशध्वः, सूक्ष्मरूपिणी विमर्शध्वः। तत्र कस्याध्वनाः किं रूपम् अस्मिन् प्रसङ्गे अस्य एतावता अध्ययनं जातं। सा च विमर्शशक्तिरिच्छात्मना कलाचतुष्टयं कूर्माङ्गवत् सङ्कूचयित्वा पञ्चकारणरूपे अकुलबिन्दौ शृङ्गाटात्मनि शृङ्गाटकं तत्कन्दाभिमानि कलाचतुष्टयं ग्रसित्वा केवले बिन्दौ विशेषबीजात्मनन्तःसारविमर्शरूपेण स्थिता त्रिपुरा परिकीर्त्यत इत्यभिप्रायः।
मूर्ति वैचित्र्य विभाव व्यववादिच्छाया प्रविकस्वरम अध्वभेदम सृजत्युच्चैः व्याप्य व्यापक भेदितम् तत्र व्याप्य व्यापक भेदेन मूर्ति वैचित्र्य विभावात् इच्छायाः यत् विकस्वरं विकासः अर्थरूपेण भवति तं व्याप्नोति यज्ञो जनस्य यच्चार चार चारकमित्युक्त संज्ञया अंगान तत्वपुरेशान तत्र चारकम इति उक्त संज्ञया चतुः संज्ञया अंगान तत्वपुरेशार्ण पदमंत्रार्थना परे उपांति उपांत्यांशारुरुं क्षेमो गिरो पुत्रः खनीरिति ये अत्र बहु कूटाक्षराणि सन्ति खनीरिति अंशांशा अंशांशा नदत् दयालीनं कायं रक्तमितीर्यते रक्तं मया त्वया योगान् मृत्युपदितम् अंशगाः निवृत्त्यादि विरश्रेष्ठाः कलाभिः पंचभिक्रमात् सामान्य पंचिकारेयं शिशोर विवक्षते व्याप्ता पंचकलावर्ण विंशत्या चतुर्ध्वया सप्ताभिः अष्टाभिर्दीर्घैरस्वैः ह्रस्वैः तथाष्टभिः प्रवृत्त प्रांग निवृत्ति प्रतिष्ठा च विद्या शांति च पंचवी शान्त्यतीतैः कवयः कल्पयन्ति कलाः कमय चतुष्कलानाम् अत्र वृत्तान्तम् आगच्छति एनं श्वः अध्येष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्मा परमार्थावभास जी नारायण Mente so vision. नमो नारायण जी।